राजाय प्रसह्याय अमृतमिहायुषे अदध्यायोषीततनो हविषन्नः प्रसङ्कृणो शग्नस्य पशोन्मे गोपाय द्विपादो ये चतुष्पदः अष्टाशफाश्चयह्याग्ने एचैकशफा आशुगाः सप्रथसभां मे गोपाय ये च सभ्याः सभासतः तानिन्द्रियावतः कुरु सर्वमायुर्वासाम् अहे बुद्धियमन्त्रं मे गोपायाम् यं वृषयस्त्रैर्वेदा विदुः रजसामान्यजोंषि साहित्रीरम् सम्राज्योगामश्वं वर्षं जगतो अभिप्रदज्ञाय हि श्रिया मा परिपापया श्रीर्याचनो गृहे लक्ष्मीराष्ट्रस्य या मुखे तया मासं सुजावहि मानो हिंसी जातवेदो गामश्वं पुरुषं जगतो अभिप्रदज्ञाय हि श्रिया मा परिपातया नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः त्वं तदा पापो ज्योतिरसोऽमृतं ब्रह्मभोर्भवस्वरो राजाय प्रसह्य साहिने यज्ञो वै विष्णुः यज्ञ एवं ततः प्रतिष्ठति श्रोत्रजुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् समुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविपद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मीं सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्नां सर्वदा पाशमभीतिपुत्रां करैर्वहन्तीं कुमरासनस्थां बालार्ककोटिप्रतिभां नेत्रां हृदे मां वां योगीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते विष्णुपत्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्री वरलक्ष्मी देवी नमः पादारविन्दयोः दिव्य स्वर्ण वेदोक्त मंत्र पुष्पाक्षतांजलि समर्पयामि प्रदक्षिणत्रयं कृत्वा यानि कानि पापानि जन्मान्तर्कृतानि तानि तानि प्रणश्यन्ति लक्ष्मीपतिपति पापोऽहं पापुर्माहं पापात्मा पापसम्भवः राहिमान् प्रादेवासरणादुत्तरः अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो आत्मपरिक्षणस्कारं समर्पयामि छत्रमाच्छादयामि పొందారు మునులారా శివుడు పార్వతీకి ఉపదేశించిన ఈ వరలక్ష్మి వ్రత విధానాన్ని సవిస్తారంగా మీకు వివరించాను. ఈ కథ విన్నా ఈ వ్రతం చేసినప్పుడు చూసినా కూడా సకల సౌభాగ్యాలు శ్రీ సంపదలు ఆయురారోగ్య ఐశ్వర్యాలు సిద్ధిస్తాయి అని సూత మహాముని శౌనకాది మహర్షులకు చెప్పారు. ఈ కథ क्षीराब्धितमजायै नमः ओम विश्वसाक्षिण्ये नमः ओम चन्द्रसहोदर्ये नमः ओम हरिवल्लभायै नमः ओम तोरणग्रन्थिदेवताभ्यो नमः लं द्वितत्वात्मिकायै गन्धं समर्पयामि हम आकाशतत्वात्मिकायै पुष्पं समर्पयामि यं वायुतत्वात्मिकायै धूपं परिकल्पयामि
రం తేజస్తత్వాత్మికాयै దీపం పరికల్పయామి బం అమృతత్వాత్మికాयै తోరణగ్రంథిదేవ్యై నమః అమృతోపహారనైవేద్యం తమాళం అంగీకృతాఖిల విభూతిరపాంగలీలా మంగళదేవతాయాః ముగ్ధా ముహుర్విదధతి వదనే మురారే ప్రేమత్రపా ప్రణిహితాని గతాగతాని మాలాదుషోన్మధుకరీవ మహోత్పలేయా సామే శ్రియం దిగతు సాగర సంభవాయాః విశ్వామరేన్ హారావళీవ హరినీలమయీ విభాతి కామప్రదామి కుంకుమం శోభనం దివ్యం సర్వదా మంగళప్రదం మయా నీతం మహాదేవి తుభ్యం దాస్యామి సుందరీ ఇది కుంకుమ విలేపనం సమర్పయామి యై నమః ఓష్ఠౌ పూజయామి ఓం సునాసికాయై నమః నాసికాం పూజయామి ఓం సునేత్ర్యై నమః నేత్రే పూజయామి ఓం రమాయై నమః ఓం కర్ణో పూజయామి ఓం కమలాలయాయై నమః శర పూజయామి శ్రీవరలక్ష్మీదేవ్యై నమో నమః సర్వాణ్యంగాని పూజయామి శ్రీవరలక్ష్మీదేవ్యాः ప్రీతయే అష్టోత్తరశతనామార్చన పూజాం కరిష్యే ఓం ప్రకృత్యై నమః ఓం వికృత్యై నమః ఓం విద్యాయై నమః ఓం సర్వభూతహితప్రదాయై నమః ఓం శ్రద్ధాయై నమః ఓం విభూత్యై నమః ఓం సురభ్యై నమః ఓం परमात्मिकायै नमः ओं वाचे नमः ओं पद्मालयायै नमः ओं पद्मायै नमः ओं हृदये नमः ओं स्वाहायै नमः ओं स्वधायै नमः ओं सुधायै नमः ओं धन्यायै नमः ओं हिरण्मय्यै नमः ओं लक्ष्मी नमः ओं नित्यपुष्टायै नमः ओं विभावन्त्यै नमः ओं दीप्तायै नमः ओं वसुधायै नमः ओं वसुधायै नमः ओं कमलायै नमः ओं कान्तायै नमः ओं कामाक्षी नमः ओं प्रदुधवायै नमः ओं अनुग्रहप्रदायै नमः ओं हरि नमः ओं प्रमदायै नमः ओं हरिवल्लभायै नमः ओं अशोकायै नमः ओं अमृतायै नमः ओं दीप्तायै नमः ओं धर्मदयायै नमः ओं करुणायै नमः ओं लोकमात्रे नमः ओं पद्मप्रियायै नमः ओं पद्महस्तायै नमः ओं पद्माक्षी नमः ओं पद्मसुन्दरी नमः ओं पद्मोद्धवायै नमः ओं पद्ममुख्यै नमः ओं पद्मनाभप्रियायै नमः ओं रमायै नमः ओं पद्ममालाधरायै नमः ओं पद्मिन्ये नमः ओं पद्मगन्धिन्ये नमः ओं पुण्यगन्धायै नमः ओं सुप्रसन्नायै नमः ओं प्रसन्नमुख्यै नमः ओं प्रभायै नमः ओं चन्द्रवदनायै नमः ओं चन्द्रायै नमः ओं चन्द्रसहोदर्यै चतुर्भुजायै नमः ओं चन्द्ररूपायै नमः ओं ओं आज्ञावजनन्यै नमः ओं पुष्ट्यै नमः ओं शिवाय नमः सर्वभूतनमनाय नमो मनोन्मनाय नमः दधनास्नपयामि शुक्रमसीति आज्यम् ओं शुक्रमसि ज्योतिरसि तेजोसि देवो वस्सवितोत्पुनात्मच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः आज्येन स्नपयामि मधुवातारुतागते मधुक्षरन्ति सिन्धवः माध्वीनः सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगोरजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माध्वीर्गावो भवन्तु नः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयातु मधुना स्नपयामि ओं स्वादुपवस्पतिव्याय जन्मने स्वादुरिन्द्राय सुभवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम् अदाभ्यः ओं ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो ओं याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वगुम्भसः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतय उमापतये अशुपतये नमो नमः आर्द्रां पुष्करीं पुष्टिं सुवर्णां हेममालिनीं सूर्याभिर्मयीं लक्ष्मीं जातवेदममावः आम्राय करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्राभिर्मयीं लक्ष्मीं जातवेदममावः तामहादः जातवेदो लक्ष्मीमनपदामिनीं यस्यां हिरण्यं प्रभूतं गावोदास्योषादित्येजं पुरुषानहं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयातु श्रीलक्ष्मीदेव्यै नमो नमः पंचामृतेन फलोदकेन शुद्धोदकेन स्नानं समर्पयामि అటు కూడా కొద్ది చల్లితే బాగా కలుషం కలశం ఒకసారి
गौरी विभाज सलिलानितक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवशी सहस्राक्षरा परमे व्योमन् ओम सत्तमवजित उरापुणन्तो यत्र धीरा मनसा वाचमत्कथा अत्रा सखाय सख्यानि जानते भद्रेशा लक्ष्मीर्महिताधिवाची ओम प्रणो देवी सरस्वती वाजेभिर्वादिनीवती पवित्र्यवतु ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदा श्रीं ह्रीं श्रीं श्री महालक्ष्मी नमः ओम पद्मासने पद्मगिरे सर्वलोकैकपूजिते नारायणप्रिये देवी सुप्रीता भव सर्वदा क्षीरोदार्णवसम्भूते कमले कमलालये सुस्थिरा भव मे गेहे सुरासुरनमस्कृते ओम लक्ष्मीं क्षीरसमुद्रराजतनजां श्रीरङ्गधामेश्वरीं नासीभूत समस्तजन्मतां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सदहिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जगलक्ष्मीः सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा पराङ्कुशोपाशमभीतिमुद्राङ्कैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहं वां जगदीश्वरीं ताम्